रोषदोषपरितात्मा व्यक्तं लोकविनाशनः इति चिन्तयदस्तस्य निमित्तान्युपवेदिरे पूर्वमप्युपलब्धानि साक्षात् पुनरचिन्तयत् अथवा चारु सर्वाङ्गी रक्षिता स्वेन तेजसा न नशिष्यति कल्याणी नाग्निनग्नौ परवर्तते न हि धर्मात्मनस्तस्य भार्या ममित तेजस स्वचारित्राभिगुप्तां तां स्पृष्टुमर्हति भावक नूनं रामप्रभावेन वैदेह्या सुकृतेन च यन्मां दहनकर्मायं नादहत् हव्यवाहनः त्रयाणां वरदादीनां प्राद्रूणां देवचाचया रामस्य च मनकान्दा सागतं विनश्यसि यद्वा दहनकर्मायं सर्वत्र प्रभुरव्यय न मे दहति लाङ्गूलं कथमार्यं प्रदक्ष्यति पुनश्च चिन्तयत् तत्र हनुमान् विस्मितस्तदा हिरण्यनाभस्य गिरेर्जलमध्ये प्रदर्शनं तपसा सत्यभाग्येन अनन्याद्वाच भर्तरि अभिशा निर्दहेदग्निं न दामग्नि प्रदक्ष्यति सतता चिन्तयन् तत्र देव्या धर्मपरिग्रहं शुश्राव हनुमान् वाक्यं चारणानां महीतात्मनाम् अहो खलु कृतं कर्म दुष्करं हि हनुमता